अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तु कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचश्च ये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिताः पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मन्दहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारः साधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धया च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्। अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः
नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचष्टये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मन्दहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराये वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धया च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम् अथ तन्त्रशान्तिः ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्तानराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचष्टये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः
ये ये पापधेयसु दूषणरता मंदिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मंदहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धया च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्। अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचश्च ये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वताः कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मंदिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मंदहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः
सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धयाच्चये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्। अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचष्टये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तूरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मन्दहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धयाच्चये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्। अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा
नश्यन्तु दूषकानराः साधकानां शिवाः सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचश्च ये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मन्दहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराये वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धया च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम् अथ तन्त्रशान्तिः ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु
इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचष्टये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टस्य ये साधकाः दृष्टवा चक्रमं पूर्वं मन्दहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धया च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम् अथ तन्त्रशान्तिः ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचष्टये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगा चैव पर्वता कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने
वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टश्च ये साधकाः दृष्ट्वा चक्रमं पूर्वं मंदहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धयाच्च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारसाधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्। अथ तन्त्रशान्तिः। ॐ नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवा सन्तु आम्नायां परिपातिनां जयन्ती मातरः सर्वा जयन्ती योगिनी गणाः जयन्ती सिद्धडाकिन्यो जयन्ती गुरुपङ्क्तयः जयन्ती साधका सर्वे विशुद्धा साधकाश्च ये जयन्ती पूजसमयाचार सम्पन्ना कात्ता नराः नदन्तु चाणिमा सिद्धा नन्दन्तो कुलपालकाः देवता सर्वे तृप्यन्तु इन्द्राद्या वास्तुदेवताः च चन्द्रसूर्यदयो देवा तृप्यन्तो भक्तिततः मम नक्षत्रिणी ग्रहा योगा करणारायचश्च ये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहाः ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे वेदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये ये पापधेयसु दूषणरता मन्दिदा पूजने वेदाचार्य विमर्दनेष्ट हृदया भ्रष्टश्च ये साधकाः दृष्ट्वा चक्रमं पूर्वं मंदहृदया ये पोलिका दूषकास्ते ये यान्तु विनाशमत्र समयश्रीभैरवस्याज्ञया द्वेष्टारसाधकानां सदेमाप्नयदूषकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पीशिते सुताः हे वा शक्तिपरायणां शिवपराजे वैष्णवा साधवः सर्वस्मादखिलेश्वराधे मजपं सैव सुरे सन्ततं
शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णस्य बुद्धयाच्च ये सेवन्ते त्रिपुरं त्वद्भेत् मतयो गच्छन्तु मोक्षदन्ते शत्रवो नाशमायान्तु मम निन्दाकरणचये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्र आनन्दं स्तोत्रमुत्तमम् इति श्रीतन्त्रशान्तिस्तोत्रं सम्पूर्णम्।